ॐ एष वै सोमराजायो यजते प्रातिष्ठत्या दधति प्राचीदिग्भागे इन्द्रो देवता इन्द्रप्रसादात् राज्याभिवर्धनमश्नुते तेन प्राचीन्दिशञ्जयति तन्दक्षिणा परिवहन्ति दक्षिणदिग्भागे धर्मराजो देवता धर्मराजप्रसादात् आयुष्याभिवर्धनमश्नुते तेन दक्षिणान् दिशञ्जयति तं प्रत्यञ्चमावर्तयन्ति प्रतीची दिग्भागे वरुणो देवता वरुणप्रसादात् पुत्रपौत्राभिवर्धनमश्नुते तेन प्रतीचीन् दिशञ्जयति तमुदीची तिष्ठतमुपावहरन्ति उदीची दिग्भागे कुबेरो देवता कुबेरप्रसादात् धनधान्याभिवर्धनमश्नुते तेनोदीचीन् दिशञ्जयति सर्वदिग्भागे ब्राह्मणो देवता ब्राह्मणप्रसादात् सकलसाम्राज्याभिवर्धनमश्नुते तेन सर्वान् दिशञ्जयति सोमेन राज्ञा सर्वा दिशो जयति य एवं वेद तासामेषा परा भवति तस्यैषा परा भवति तस्योत्तरा भूयसे शुभवचनाया वृषशैलाधिप एव दैवतन्नः वृषभाद्रीस्पर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीश्रीनिवासः परदैवतन्नः श्रीश्रीनिवासः परमन्धनन्नः श्रीश्रीनिवासः कुलदैवतन्नः श्रीश्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयि तु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमावीधाच्छोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीप्रसन्नवेङ्कटेश्वरप्रसादसिद्धिरस्तु सकलकल्याणसमृद्धिरस्तु आचन्द्रतारार्कं वंशाभिवृद्धिरस्तु।